नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। हूती विद्रोहिणः भारतीय जहाजं प्रति क्षेपणास्त्रं प्रहारितवन्तः। हूती विद्रोहिणः रूस देशात् तैलं गृहीत्वा आगतस्य भारतस्य जहाजं प्रति क्षेपणास्त्रं प्रहारितवन्तः। कतिपय दिनानि शान्तः स्थित्वा पुनः लालसागरः अशान्तः भवति। यमनस्य विद्रोही समूह हूती पुनः एकवारं लालसागरे एकस्य जहाजस्य उपरि आक्रमणं कृतवान्। शुक्रवासरे आक्रमणे एकस्य जहाजस्य क्षतिः अभवत् इति कथ्यते। परन्तु इस्राएलस्य गाजा देशे आक्रमणस्य विरोधे ईरान देशेन सह हूती विद्रोही समूह गत नवेम्बर मासात् आरभ्य लालसागरे निरन्तरम् आक्रमणं कुर्वन् अस्ति। रेल विभागेन महत् निर्णयः कृतः। रेलयाने जलकूपी न प्राप्यते। भारतीय रेलयाने जलकूपयः न प्राप्यन्ते। विशेषतः वंदे भारत एक्सप्रेस, कपाली तथा शताब्दी एक्सप्रेस इत्यत्र 1 लिटर जलस्य कूपी उपलब्धा नास्ति। एतद् भारतीय रेल विभागेन सूचितमस्ति। एतेषु सर्वेषु रेलयानेषु प्रत्येकं यात्रिकं यात्रायाः आरम्भात् पूर्वं 1 लिटर पेयजलं प्राप्नोति। परन्तु एताः सुविधाः इदानीं स्थगिताः भविष्यन्ति। मणिपुरे पुनः हिंसा। 2 आरक्षिजनौ मृतौ अभवताम्। मणिपुरः पुनः अशान्ति प्राप्नोति। गलिकानामपि प्रहारं भवति। कुकी समुदायेन केन्द्रीय आरक्षि बलस्य उपरि आकस्मिकम् आक्रमणं कृतम् अस्ति। केन्द्रीय आरक्षित सेना जनानाम् उपरि आकस्मिकम् आक्रमणं कृतवान् अस्ति। 2 आरक्षिजनौ मृतौ इति कथ्यते। मणिपुरस्य विष्णुपुरमण्डलस्य नरनसेनानगरे एतादृशी घातकघटना अभवत्। देशस्य 4 विमानस्थानकेषु विस्फोटकप्रहारस्य भयम्। देशस्य 4 विमानस्थानकानां विस्फोटनस्य तर्जनं वर्तते। कोलकाता विमानस्थानक सहितस्य देशस्य 4 विभिन्न विमानस्थानकेषु विस्फोटकाः स्थापिताः इति ईमेल पत्रे सूचना अस्ति। एषा वार्ता प्राप्तमात्रेण प्रशासने आतङ्कः उत्पन्नः अभवत्। सीएसएफ संस्थायाः वरिष्ठ अधिकारी अवदत् यत् देशस्य 4 भिन्न विमानस्थानकेषु विस्फोटकाः स्थापिताः इति सूचना एप्रिल मासस्य 26 दिनाङ्के ईमेल माध्यमेन प्राप्तम् अभवत्। अमेरिका देशे घातका मार्ग दुर्घटना 3 भारतीयाः महिलाः मृताः। पृथिव्याः सर्वस्मिन् देशे मार्ग दुर्घटनायाः वार्ता श्रूयन्ते इति सूचना अस्ति। अमेरिका देशे भयङ्करी मार्ग दुर्घटना अभवत्। 3 जनाः मारिताः, मृताः भारतीयाः इति सूचना अस्ति। मृतानां 3 गृहं गुजरातस्य आनन्दमण्डले अस्ति। सूचनानुसारं ते एसयूवी वाहनेन गच्छन्ति स्म। अन्यान् सर्वान् मार्गान् अतिवेगेन यानम् अतिक्रमति स्म। फलं भारसाम्यं त्यक्त्वा वृक्षं प्रहारं कृतवान्। 37 यात्रिविशिष्टं बस् यानम् अग्नौ प्रज्वलितम्। भयङ्करः दृश्यः प्रकाशितः। यात्रिवाही बस् यानम् अग्नौ प्रज्वलितम् अभवत्। बस् याने 37 यात्रिणः आसन्। समग्र घटना एकं भयङ्करं दृश्यम् अस्ति यत् सामाजिक गणमाध्यमेषु प्रचलति। अद्य प्रातः मुम्बै पुणे एक्सप्रेस राष्ट्रीय रेलमार्गे निज बस् यानम् अग्निना प्रज्वलितम्। एतद् बस् यानं मुम्बैतः प्रत्यागच्छति स्म। परन्तु बडग्राम आरक्षि स्थानकस्य समीपं ग्रामं प्राप्य चक्रिकायाः विस्फोटः अभवत्। बालेश्वर रेलस्थानकात् 21 युवतयः उद्धारिताः अभवन्। आन्ध्रप्रदेशं गच्छन्ति बालेश्वर स्थानकात् 21 युवतयः उद्धारिताः। आन्ध्रस्थानकक्षेत्रे कपास उद्योगे कार्यं कर्तुं मयूरभञ्जस्य एकेन भ्रष्टेन एताः युवतयः प्रलोभिताः आसन्। दुष्टजनः युवतीः विशेष बस् यानेन बालेश्वर स्थानकं प्रति आनीतवान्। ततः युवतयः रेलयानेन आन्ध्रदेशं गच्छन्ति आसन्। अस्मिन् समये रेल विभागेन एताः युवतयः उद्धारिताः आसन्। प्रचण्ड ग्रीष्मस्य प्रवाहः समग्र राज्ये प्रचलति। ह्यः मध्याह्नसमये भुवनेश्वरे 44 डिग्रीतः अधिकः उत्तापः आसीत्। अद्य विशेषतः उत्तर ओडिशा पश्चिम आन्तरिकमण्डलेषु 45 डिग्रीतः अधिकं तापमानं भवितुम् अर्हति। एतेषां क्षेत्राणां कृते मौसमविभागेन रक्तवर्णीय सूचना प्रदत्ता अस्ति। अग्रिम 30 दिनाङ्कपर्यन्तम् उत्तापतः शान्तिः नास्ति। परन्तु मे मासस्य 1 दिनाङ्कपर्यन्तम् एतावत्ता महती वृष्टेः सम्भावना नास्ति। अतः विरामः न भविष्यति इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।